कर्म मिश्र भक्ति श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। वेदैः सर्वाणि कर्माण्यफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन्यानि नैष्कर्म्यमीश। मा भूत्पेदैर्निषिद्धे कुहचिदपि मनः कर्मवाचां प्रवृत्तिः। दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे। यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृत्यां सत्त्वैकरूपां दृशति हृदि मृति क्वापि वा भावयित्वा। पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदै विभो त्वत्प्रसादं भजेयम्। स्त्रीशूद्रास्त्वत्कथादिश्रवणविरहिता आसतां ते दयार्हाः त्वत्पादात् सन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान्। वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृता माम्। पापोऽयं कृष्णरामेत्यभिलपति निजं कूहितुं दुश्चरित्रं। निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि। भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतींस्तादृशं मा कृथा माम्। श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः। त्रेतायां सृक्सुवाद्यं कितमरुणतनुं यज्ञरूपं यजन्ते। सेवन्ते तन्त्रमार्गैर्विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैरिह कलिसमये मानुषास्त्वां भजन्ते। सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैरखिलदनचिरात् त्वत्प्रसादं भजन्ते। जातास्त्रेता कृतादावपि हि किल कलौ सम्भवं कामयन्ते। देवात्तत्रैव जातान् विषयविषरसैर्मा विभो वञ्चयास्मान्। भक्तास्तावत् कलौ स्युर्द्रमिलभुवि ततो भूरिशस्तत्र चोच्चैः। कावेरीं ताम्रपर्णीमनु किल कृतमालां च पुण्यां प्रतीचीम्। हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चत्रसं त्वय्याशापाशैर्निबध्य भ्रमयन भगवन् पूरयत्वन्निषेवाम्। दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित्परीक्षिद्धन्तुं व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात्। त्वत्सेवात्याशु सिद्ध्येदसदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते
तत्र शिक्षयैनं गंगा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्यैकलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीति यबिदधुर्षयस्तेषु मां सज्जयेथाः देवर्षीणां पितॄणामपि न पुनर्नि किं करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः।